CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 29। द्वितीयः पाठः। एषः कः, एषा का, एतत् किम्। पुल्लिङ्गम्। एकवचनं, द्विवचनं, बहुवचनं। बालकः, बालकौ, बालकाः। वृक्षः, वृक्षौ, वृक्षाः। गजः, गजौ, गजाः। स्त्रीलिङ्गम्। एकवचनं, द्विवचनं, बहुवचनं। बालिका, बालिके, बालिकाः। पृष्ठसङ्ख्या 30। वैद्या, वैद्ये, वैद्याः। अजा, अजे, अजाः। नपुंसकलिङ्गम्। एकवचनं, द्विवचनं, बहुवचनं। पत्रं, पत्रे, पत्राणि। चक्रं, चक्रे, चक्राणि। पुस्तकं, पुस्तके, पुस्तकानि। पृष्ठसङ्ख्या 31। क्रियापदानि। एकवचनं, द्विवचनं, बहुवचनं। पठति, पठतः, पठन्ति। पिबति, पिबतः, पिबन्ति। खादति, खादतः, खादन्ति। गच्छति, गच्छतः, गच्छन्ति। क्रीडति, क्रीडतः, क्रीडन्ति। पृष्ठसङ्ख्या 32। सर्वनामप्रयोगः। चित्रे एका बालिका अस्ति, एकः शुकः अस्ति। बालिका वदति, सः शुकः। चित्रे एका बालिका अस्ति, द्वौ शुकौ स्तः। बालिका वदति, तौ शुकौ। चित्रे एका बालिका अस्ति, बहवः शुकाः सन्ति। बालिका वदति, ते शुकाः। चित्रे एका महिला अस्ति, एकः बालकः अस्ति। महिला वदति, एषः बालकः। चित्रे एका महिला अस्ति, द्वौ बालकौ स्तः। महिला वदति, एतौ बालकौ। चित्रे एका महिला अस्ति, बहवः बालकाः सन्ति। महिला वदति, एते बालकाः। चित्रे एकः बालकः अस्ति, एका शिक्षिका अस्ति। बालकः वदति, सा शिक्षिका। चित्रे एकः बालकः अस्ति, द्वे शिक्षिके स्तः। बालकः वदति, ते शिक्षिके। चित्रे एकः बालकः, बहवः शिक्षिकाः। बालकः वदति, ताः शिक्षिकाः। चित्रे एकः व्यक्तिः अस्ति, एका बालिका अस्ति। व्यक्तिः वदति, एषा बालिका। चित्रे एकः व्यक्तिः, द्वे बालिके। व्यक्तिः वदति, एते बालिके। चित्रे एकः व्यक्तिः, बहवः बालिकाः। व्यक्तिः वदति, एताः बालिकाः। चित्रे एका बालिका अस्ति, आसन्दिकायाम् एकं फलमस्ति। बालिका निर्दिशति, तत् फलम्। चित्रे एका बालिका अस्ति, आसन्दिकायां द्वे फले स्तः। बालिका निर्दिशति, ते फले। चित्रे एका बालिका अस्ति, आसन्दिकायां बहूनि फलानि सन्ति। बालिका निर्दिशति, तानि फलानि। चित्रे एकः बालकः अस्ति, आसन्दिकायाम् एकं फलमस्ति। बालकः निर्दिशति, एतत् फलम्। चित्रे एकः बालकः, एका आसन्दिका, द्वे फले स्तः। बालकः निर्दिशति, एते फले। चित्रे एकः बालकः, आसन्दिकायां बहूनि फलानि सन्ति। बालकः निर्दिशति, एतानि फलानि। पृष्ठसङ्ख्या 33। पुल्लिङ्गम्। एकवचनं। चित्रे कक्षायाम् एकः शिक्षकः अस्ति, बहवः छात्राः सन्ति। शिक्षकः किञ्चित् निर्दिशन् अस्ति। श्यामपट्टः अपि तत्र अस्ति। सः कः? सः शिक्षकः। सः किं करोति? सः पाठयति।
किं सः भ्रमति? न, सः न भ्रमति। सः तु पाठयति। पुल्लिङ्गं द्विवचनं। चित्रे उद्याने द्वौ मयूरौ स्तः। तौ नृत्यतौ। तौ कौ? तौ मयूरौ। तौ किं कुरुतः? तौ नृत्यतः। किं तौ खादतः? न, तौ न खादतः। तौ तु नृत्यतः। पुल्लिङ्गं बहुवचनं। चित्रे बहवः बालकाः सन्ति। ते सर्वे कन्दुकेन सह क्रीडन्ति। ते के? ते बालकाः। ते किं कुर्वन्ति? ते क्रीडन्ति। किं ते गायन्ति? न, ते न गायन्ति। ते तु क्रीडन्ति। पृष्ठसङ्ख्या 34। पुल्लिङ्गम् एकवचनं। चित्रे एकः शिक्षकः श्यामपट्टे सुधाखण्डेन लिखति। द्वौ पुरुषौ तं पश्यतः। एषः कः? एषः शिक्षकः। शिक्षकः किं करोति? शिक्षकः लिखति। किम् एषः पठति? न, एषः न पठति। एषः लिखति। पुल्लिङ्गं द्विवचनं। चित्रे द्वौ बालकौ स्तः। तौ पुस्तके पठतः। एकम् अन्यत् पुस्तकमपि आसन्दिकायाम् अस्ति। द्वे लेखन्ये अपि आसन्दिकायां स्तः। एतौ कौ? एतौ बालकौ। बालकौ किं कुरुतः? बालकौ पठतः। किम् एतौ लिखतः? न, एतौ न लिखतः। एतौ तु पठतः। पुल्लिङ्गं बहुवचनं। चित्रे केचन बालकाः सन्ति। तेषां हस्ते चषकाणि फलरसपूर्णानि वा सन्ति। एते के? एते बालकाः। बालकाः किं कुर्वन्ति? बालकाः पिबन्ति। किम् एते पिबन्ति? आम्, एते फलरसं पिबन्ति। पृष्ठसङ्ख्या 35। स्त्रीलिङ्गम् एकवचनं। चित्रे एका वृद्धा अस्ति। सा उद्याने भ्रमति। सा का? सा वृद्धा। सा किं करोति? सा विहरति। किं सा क्रीडति? न, सा न क्रीडति। सा तु विहरति। स्त्रीलिङ्गं द्विवचनं। उद्याने द्वे अजे स्तः। ते चरतः। ते के? ते अजे। ते किं कुरुतः? ते चरतः। किं ते पिबतः? न, ते न पिबतः। ते तु चरतः। स्त्रीलिङ्गं बहुवचनं। चित्रे बहवः महिलाः सन्ति। ताः मार्गे धावन्ति। ताः काः? ताः महिलाः। ताः किं कुर्वन्ति? ताः धावन्ति। किं ताः गायन्ति? न, ताः न गायन्ति। ताः तु धावन्ति। पृष्ठसङ्ख्या 36। स्त्रीलिङ्गम् एकवचनं। चित्रे एका बालिका अस्ति। आसन्दिकायां खाद्यपदार्थानि सन्ति। सा खादति। एषा का? एषा लता। एषा किं करोति? एषा खादति। किम् एषा पठति? न, एषा न पठति। एषा तु खादति। स्त्रीलिङ्गं द्विवचनं। उद्याने द्वे बालिके स्तः। ते क्रीडतः। परस्परं भ्रमतः। एते के? एते बालिके। एते किं कुरुतः? एते भ्रमतः। किम् एते धावतः? न, एते न धावतः। एते तु भ्रमतः। स्त्रीलिङ्गं बहुवचनं। चित्रे उपवने बहव्यः अजाः सन्ति। ताः चरन्ति। एताः कः? एताः अजाः। एताः किं कुर्वन्ति? एताः चरन्ति। किम् एताः धावन्ति? न, एता न धावन्ति। एता तु चरन्ति। पृष्ठसङ्ख्या 37। नपुंसकलिङ्गम् एकवचनं। चित्रे एकं चन्द्रयानमस्ति। तत् चन्द्रभूमौ अस्ति। पृथिव्याः अपि एकं चित्रम् अत्र अस्ति। तत् किं? तत् चन्द्रयानं। किं तत् विमानं? न, तत् विमानं न। तत्तु
चन्द्रयानमस्ति। नपुंसकलिङ्गं द्विवचनं। चित्रे द्वे पुस्तके स्तः। एकस्मिन् रामचरितमानस इति लिखितम्, अपरे पञ्चतन्त्रम् इति लिखितम्। ते के? ते पुस्तके। किं ते पत्रे? न, ते पत्रे न, ते तु पुस्तके स्तः। नपुंसकलिङ्गं बहुवचनं। चित्रे त्रीणि रेलयानानि सन्ति। तानि कानि? तानि रेलयानानि। किं तानि बसयानानि? न, तानि बसयानानि न, तानि तु रेलयानानि सन्ति। पृष्ठसङ्ख्या 38। नपुंसकलिङ्गम् एकवचनं। चित्रे एकं दूरदर्शनम् अस्ति। तस्य सञ्चालकः अपि पार्श्वे अस्ति, रिमोट् इति। एतत् किम्? एतत् दूरदर्शनं। किमेतत् सङ्गणकं? न, एतत् सङ्गणकं न, एतत्तु दूरदर्शनमस्ति। नपुंसकलिङ्गं द्विवचनं। चित्रे द्वे फले स्तः। एते के? एते फले। किम् एते कन्दुके? न, एते कन्दुके न, एते तु फले स्तः। नपुंसकलिङ्गं बहुवचनं। चित्रे एकैकस्योपरि बहूनि पुस्तकानि सन्ति। एतानि कानि? एतानि पुस्तकानि। किम् एतानि सोपानानि सन्ति? न, एतानि सोपानानि न, एतानि तु पुस्तकानि सन्ति। उच्चैः पठन्तु, स्मरन्तु, अवगच्छन्तु च। तालिका: पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गं। पुल्लिङ्गं एकवचनं, द्विवचनं, बहुवचनं। सः, तौ, ते। एषः, एतौ, एते। कः, कौ, के। स्त्रीलिङ्गं एकवचनं, द्विवचनं, बहुवचनं। सा, ते, ताः। एषा, एते, एताः। का, के, काः। नपुंसकलिङ्गं एकवचनं, द्विवचनं, बहुवचनं। तत्, ते, तानि। एतत्, एते, एतानि। किं, के, कानि। पृष्ठसङ्ख्या 39। वयं शब्दार्थान् जानीमः। तालिका: शब्दः, अर्थः, हिन्दी, इंग्लिश। मातृभाषया अर्थं लिखन्तु। लता, वल्ली, बेल, क्रीपर। रिक्तस्थानं। फलं, फलं, फल, फ्रूट। रिक्तस्थानं। पुस्तकं, ग्रन्थः, पुस्तक, बुक। रिक्तस्थानं। अजा, छागी, बकरी, गोट। रिक्तस्थानं। सोपानम्, आरोहणं, सीढ़ी, स्टेयर्स। रिक्तस्थानं। सङ्गणकं, सङ्गणकयन्त्रं, सङ्गणक, कंप्यूटर। रिक्तस्थानं। दूरदर्शनं, दूरदर्शनं, दूरदर्शन, टेलिविजन। रिक्तस्थानं। रिक्तस्थानानि आत्मना कुर्वन्तु। वयम् अभ्यासं कुर्मः। एक उदाहरणं दृष्ट्वा रिक्तस्थानानि पूरयन्तु। यथा: बालकः, बालकौ, बालकाः। क चषकः। रिक्तस्थानं, रिक्तस्थानं। ख रिक्तस्थानं, रिक्तस्थानं, देवाः। ग सैनिकः। रिक्तस्थानं, रिक्तस्थानं। घ रिक्तस्थानं, रजकौ। रिक्तस्थानं। ङ तन्त्रज्ञः। रिक्तस्थानं, रिक्तस्थानं। 2 उदाहरणानुसारं पट्टिकातः पदानि चित्वा रिक्तस्थानेषु संयोजयन्तु। यथा: सः शुकः। सः रिक्तस्थानं, सा रिक्तस्थानं, तत् रिक्तस्थानं। पट्टिकायां पदानि सन्ति: शुकः, स्यूतः, अजा, फलं, पुष्पं, महिषी, वृक्षः, कुक्कुरः, पार्वती, पुस्तकम्। पृष्ठसङ्ख्या 40। चित्राणि दृष्ट्वा संस्कृतपदानि लिखन्तु। पुस्तकं, बालकौ, सैनिकः, वातायनं, गायिका, त्रिशूलः। 4 उदाहरणानुसारं पट्टिकातः पदानि चित्वा रिक्तस्थानेषु लिखन्तु।
पट्टिकायां पदानि सन्ति बालकः, वृक्षः, शिक्षिकः, पुष्पं, फलम्, अजाः, मापिकाः, गायिका, रजकः, फलानि, सः, लेखनी। तालिकाद्वयं, प्रथमा तालिका एकवचनं, द्वितीया तालिका बहुवचनं। यथा पुष्पं, बालकाः, क रिक्तस्थानद्वयं, ख रिक्तस्थानद्वयं, ग रिक्तस्थानद्वयं, घ रिक्तस्थानद्वयं, ङ रिक्तस्थानद्वयं। रिक्तस्थानानि आत्मना पूरयन्तु। पृष्ठसङ्ख्या 41। 5. पट्टिकायां कानिचन पदानि सन्ति तानि पदानि उचिते घटे पूरयन्तु। सैनिकः, कुक्कुरः, गायिका, महिषी, जलं, चषकः, द्वारं, फलं, वृद्धा, वृक्षः, अजा, वातायनम्, अङ्कनी, पुस्तकं, शुकः। प्रथमः घटः एषः। 1 2 3 4 5 रिक्तस्थानानि। द्वितीयः घटः एषा। 1 2 3 4 5 रिक्तस्थानानि। एतत्। 1 2 3 4 5 रिक्तस्थानानि पट्टिकातः चित्वा आत्मना पूरयन्तु। 6. उदाहरणानुसारं पट्टिकातः उपयुक्तपदं चित्वा रिक्तस्थानानि पूरयन्तु। माला, युवकौ, पाठशाला, मुखं, कमले, भवनानि, बिडालः, छात्राः, लेखन्यौ, मालाः। पाठशालायाः एकं चित्रमस्ति। यथा सा का, सा पाठशाला, सः कः, नित्यैः रिक्तस्थानं, तौ कौ, नित्यैः रिक्तस्थानं, ते के, नित्यैः रिक्तस्थानं, सा का, नित्यैः रिक्तस्थानं, ते के, नित्यैः रिक्तस्थानं, ताः काः, नित्यैः रिक्तस्थानं, तत् किं, नित्यैः रिक्तस्थानं, ते के, नित्यैः रिक्तस्थानं, तानि कानि, नित्यैः रिक्तस्थानं। 7. निम्नलिखितानि वाक्यानि अधिकृत्य उदाहरणानुसारं प्रश्ननिर्माणं कुर्वन्तु। यथा सः गजः, सः कः, क सः बालकः, रिक्तस्थानं, ख सा लता, रिक्तस्थानं, ग सा नदी, रिक्तस्थानं, घ तत् फलं, रिक्तस्थानं, ङ सः वृक्षः, रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरयन्तु। पृष्ठसङ्ख्या 42। 8. परस्परं सम्बद्धानि पदानि संयोजयन्तु। रिक्तस्थानेषु पूरयन्तु च। तालिकाद्वयं क कमलं, ख लेखकः, ग फलं, घ नर्तकः, ङ चालकः, च गायिका। द्वितीयायां तालिकायां गायति, चालयति, विकसति, लिखति, पतति, नृत्यति। यथा कमलं विकसति, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं, च रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरयन्तु। 9. कोष्ठकेभ्यः उचितानि पदानि चित्वा वाक्यानि रचयन्तु। यथा कः, का लिखति, लेखकः लिखति, छात्रः लिखति, सा लिखति, क कः, का धावति। कोष्ठके बालकाः, बालिका, शुनकः। 3 रिक्तस्थानानि। ख कः, का पठति, सुरेशः, जानकी, नलिनी इति कोष्ठके 3 रिक्तस्थानानि। ग किं पतति, कोष्ठके फलं, जलं, कुसुमं। 3 रिक्तस्थानानि। घ का कः गच्छति, कोष्ठके शिक्षिका, बालिका, तन्त्रज्ञः। 3 रिक्तस्थानानि। ङ का कः किम् अस्ति, कोष्ठके माता, पिता, वाहनं। 3 रिक्तस्थानानि। रिक्तस्थानानि आत्मना पूरयन्तु। योग्यताविस्तरः। अकारान्तः शब्दः। यस्य शब्दस्य अन्ते अवर्णः अस्ति सः अकारान्तः शब्दः भवति। एतादृशः शब्दः पुल्लिङ्गे अथवा नपुंसकलिङ्गे भवति।
यथा बालक धन अ, फल धन अ, हस्त धन अ, ज्ञान धन अ, अज धन अ, गृह धन अ। पृष्ठ संख्या 43। आकारान्तः शब्दः यस्य शब्दस्य अन्ते आवर्णः अस्ति सः आकारान्तः शब्दः भवति। एतादृशः शब्दः प्रायशः स्त्रीलिङ्गे भवति। यथा बालिक धन आ, रम धन आ, लत धन आ। ईकारान्तः शब्दः यस्य शब्दस्य अन्ते ई वर्णः अस्ति सः ईकारान्तः शब्दः भवति। ईकारान्तः शब्दः प्रायशः स्त्रीलिङ्गे भवति। यथा नद धन ई, लेखन धन ई, घट धन ई। तालिका तत् एतत् किम्। दकारान्तस्य पुल्लिङ्गस्य तद् शब्दस्य प्रथमैकवचनं रूपं सः इति। दकारान्त पुल्लिङ्गस्य एतद् शब्दस्य प्रथमैकवचनरूपम् एषः इति। दकारान्त स्त्रीलिङ्गस्य तद् शब्दस्य प्रथमैकवचनरूपं सा इति। दकारान्त स्त्रीलिङ्गस्य एतद् शब्दस्य प्रथमैकवचनरूपम् एषा इति। दकारान्त नपुंसकलिङ्गस्य तद् शब्दस्य प्रथमैकवचनरूपम् एषा इति। दकारान्त नपुंसकलिङ्गस्य तत् शब्दस्य प्रथमैकवचनरूपं तत् इति। दकारान्त नपुंसकलिङ्गस्य एतत् शब्दस्य प्रथमैकवचनरूपम् एतत् इति। मकारान्त पुल्लिङ्गस्य किं शब्दस्य प्रथमैकवचनरूपं कः इति। मकारान्त स्त्रीलिङ्गस्य किं शब्दस्य प्रथमैकवचनरूपं का इति। मकारान्त नपुंसकलिङ्गस्य किं शब्दस्य प्रथमैकवचनरूपं किम् इति। परियोजनाकार्यम् 1. गृहजनानां मित्राणां वा साहाय्येन 15 गृहवस्तूनामानि लिङ्गविभागेन लिखन्तु। पृष्ठसङ्ख्या 44। 2. अधः केचन व्यावहारिकाः शब्दाः सन्ति तेषाम् अर्थः शिक्षकस्य साहाय्येन अन्विष्य लिखन्तु। तालिका अकारान्त पुल्लिङ्गम्, आकारान्त स्त्रीलिङ्गम्, ईकारान्त स्त्रीलिङ्गम्, अकारान्त नपुंसकलिङ्गम्। आसन्दः बालिका, लेखनी, फलं, सुधाखण्डः, महिला, अङ्कनी, उपनेत्रम्, स्यूतः, शाटिका, दूरवाणी, युतकम्, विद्यालयः, पेटिका, कूपी, मन्दिरम्, वृक्षः, पादुका, द्रोणी, भवनम्, कटः, उत्पीठिका, नदी, वातायनम्, तालः, रोटिका, घटी, व्यजनम्, दर्पणः, स्थालिका, नर्तकी, भोजनम्, दीपः, कुञ्चिका, वेणी, कदलीफलम्, घटः, सूचिका, कर्तरी, पाथेयपात्रम्, दण्डदीपः, तूलिका, गृहिणी, द्वारम्, गजः, मञ्जूषा, मार्जनी, वलयम्, नागदन्तः, छुरिका, सम्मार्जनी, उद्यानम्, रजकः, गृहगोधिका, सखी, सूच्यौषधम्, धीवरः, धूमनलिका, आकाशवाणी, उपांशुकम्, युवकः, दिनदर्शिका, वर्णलेखनी, पादांशुकम्, प्रश्नः, खट्वा, जननी, दिनम्, शुनकः, शाखा, नारी, उत्तरम्, आचार्यः, शिक्षिका, नगरी, उष्णीषम्, खगः, गुलिका, पुनः पूरणी, वस्त्रम्, सागरः, पिपीलिका, कुमारी, नगरम्। द्वितीयपाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चञ्चल कुमारी, ध्वन्याङ्कनं मञ्जू कुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी, एवञ्च प्रस्तुतिः CIET NCERT
नवदेहली भारतम्।